नमस्कार, હું શુભિધિ। કોરોના કાળને જોતા ભોલે બાબા વખતે ઘર પર જ પોતાની પૂજા કરાવી રહ્યા છે। ઇતિહાસમાં પ્રથમ વખત બાબા બર્ફાનીની આરતીનું સીધું પ્રસારણ કરવામાં આવી રહ્યું છે। આજથી લાખો કરોડો ભક્તોને ઘરે બેઠા જ ભોલેનાથના દર્શનનો લાહવો મળી રહ્યો છે। અમરનાથ યાત્રા 2020 માટે આજે ચડી મુબારકનું પદાર્પણ કરવામાં આવી રહ્યું છે। સાથે જ બાબા અમરનાથજીની ગુફામાં ભવ્ય આરતીનું આયોજન પણ કરવામાં આવ્યું છે। આરતીનું પ્રસારણ તમને બતાવી જ રહ્યા છીએ અત્યારે। સાંજે પણ 5:30 વાગ્યાથી 6 વાગ્યા સુધી આ આરતીના દર્શન આપને થશે। ओम पाद्योरपाद्यं हस्त्योरर्घ्यं मुखे आत्मन्यं सर्वांगेषु नाड्यं समर्पयामि। नस्य महिमातो यायां च पुरुषः पादो विश्वभूतानि प्रिमानस्यामृतं दिवि उदे पुरुषः पादो देहावतु पुनः ततो विराजोऽधिपुरुकः स जातोऽध्यरिजतपशात् भूमिमधोपुरः महाकाय सूर्यकोटिसमप्रव निर्विघ्नं गुरु सर्वकारेषु सर्वदा। सरन्मादरं पुरः पितरं च प्रयन्तस्त्वः ईश्वराय नमः। द्राय नमः। कार्तिकाय नमः। चारुचन्वतंसं रत्नाकल्पोज्ज्वलाङ्गं वर्षमृगवराभीतिहस्तं प्रसन्नां पद्मासीनं समन्तास्तुतुमर्गनैर्व्याघ्रकीर्तिं वसानं विश्वाजं विश्ववन्द्यं निखिलवहरं पञ्चवक्त्रं त्रिनेत्रम् ध्यानं ध्यानाति पुष्पाणि समर्पयामि। इन्द्रो बृहदश्रवाः स्वस्ति नाम्बूः विश्ववेदाः स्वस्ति नस्तारिक्षो अर्ष्टणेमिः स्वस्ति नो बृहस्पतिर्दधातु ऋषन्तहस्तेभ्यः शिवाङ्गे तदा कुरु माहि गुंसि पुरुखं जगतम् वचसा त्वा गिरिचाच्छा वदामसि यथा नः सर्वमिच्छदयक्षगु सुमना असतम् ग्रीवाय सहस्राक्षाय मेरुषे अधो जे स्वानोऽहं देव्यो करन् नमः। भरतमुभयोर्याज्ञो याम यास्यते हस्त एकवः भराता भगवो भव मदन्दहय प्रिया अदुहद हस्तो हत स्ववानवो प्राणविष्टय अधियो यान्विन्द्रदे हरि ओमोकदेः प्रतिमोददं वृषभदेः प्रसूवरेः अश्व इव सैत्वरिः वीरुदा वायुविष्णवः ओम मुखा शिवो नः सुमना ॐ प्राणाय स्वाहा पानाय स्वाहा ध्यानाय स्वाहा स्मानाय स्वाहा उदानाय स्वाहां याः फलिनीर्या फला बह्वाया च बह्विनिः बृहस्पति प्रसूता स्थानो मुञ्जन्वगुंहसः श्री अमरनाथाय नमः। फलं समर्पयामि। ताम्बूलं तद्विदक्षिणां समर्पयामि। फिर बाबा जी को प्रणाम करें। ओम नमः शंभवाय च मयो भवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च। बाबा जी की आरती करेंगे। ओम इदगुं हविः प्रयननं मे अस्तुरशवीरगुं सर्वगणगुं स्वस्तये आत्मसनि त्रयासनि पशुसनि लोक्यसन्न्यवयसनि अग्निवीत्रयां बहुलां मे करोत्पन्नं वयोरेतो अस्मासुदत्त। ओं त्र्यम्बकं जजामहे सुगन्धिं पुष्टिं वर्धनं
उर्वारुकमिव वन्दना मृत्योर्मुक्षीयमामृतात् ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमस्ते रुद्रमन्यव हुतोतैकवे नमः बाहुव्यामुदते नमः ॐ कर्पूरगौरं वतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं नमामि त्वमेव माता च पिता त्वमेव त्वमेव बन्धु च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देवदेव हरे मुरारे मधुकेशहारे गोविन्द गोपा रमाकं किशोरे ज्ञानं प्रदेहि शरणं प्रदेहि दिव्यां प्रदेहि भगवान् नमोऽस्तुते आयुकिमानो गोकुमानो द्रवामिनो बद्रिहविष्मन्तः सदमित्वा सचन्त यत्र पूर्वे साध्याः सन्ति देवाः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् श्री अमरनाथाय नमः मन्त्रपुष्पाञ्जलिं समर्पयामि आदिपदक्षिणाकरे ॐ जे तीर्थानि प्रचरन्ति श्रीका हस्तानि खङ्गिनः ते खागुं सहस्रयोजने वदन्मानि तन्मसी भवजी को प्रणाम करें वंदे देव उमापतिं सुरगुरुं वंदे जगत्कारिणं वंदे पन्नगभूषणं मृगधरं वंदे पशूनां पतिं वंदे सूर्यशशाङ्कवह्निनयनं वंदे मुकुन्दं प्रियं वंदे भक्तजनाश्रयं च वरदं वंदे शिवां शंकरं बोलिए शंकर भगवान की गणपति महाराज की पार्वती मैया की नमः पार्वती पते हर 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 महादेव शिव शंभू सुनवीर चलाएं।